सच्चारित्र्येण जयद्दुष्टं रामचन्द्रभट्टः बिदर् कर्णाटकम्। कस्मिंश्चित् ग्रामे शेरसिंहः नाम कश्चन कृषिवलः वसति स्म। सः सिंहः इव क्रूरः बलशाली च। सः प्रतिपदं कलहं करोति स्म। सः कस्यापि गृहं न गच्छति अथवा कमपि न बन्धते। अतः तं महाहङ्कारिणं भावयन्तः ग्रामजनाः अपि तेन मेलितुं न इच्छन्ति स्म। दयारामः नाम कृषिकः तम् एव ग्रामम् आगत्य वासम् आरब्धवान्। सः सरलः उत्तमः च। सर्वैः जनैः सह नम्रतया सम्भाषणं तस्य स्वभावः। सर्वेषां साहाय्यकरणं तस्य प्रवृत्तिः। तस्मात् सर्वे कर्षकाः अचिरात् एव तस्मिन् आदरवन्तः जाताः। कदाचित् कश्चन दयारामम् उक्तवान्, भवान् कदापि शेरसिंहस्य गृहं न गच्छतु। सः क्रूरः, कठिनः, कलहशीलः च। अतः तस्मात् सर्वदा दूरे स्थितिः एव वरम् इति। तदा दयारामः उक्तवान्, मया सह यदि सः कलहं कुर्यात् तर्हि अहं तं मारयेयम् एव इति। इदं वचनं श्रुत्वा सर्वे अपि कृषिकाः उच्चैः हसितवन्तः। अयं दयारामः नितरां दयालुः, भर्त्सने अपि अशक्तः। अयं कथं वा मारणे शक्तः भवेत् इति परस्परम् अवदन्ते। किन्तु कश्चन पिशुनः दयारामस्य वाक्यं शेरसिंहः श्रापितवान्। एतत् श्रुत्वा शेरसिंहः नितरां क्रुद्धः अभवत्। तत् आरभ्य दयारामविषये वैरम् आरब्धं तेन। दयारामस्य क्षेत्रं प्रति सः स्वस्य वृषभान् प्रेषितवान्। तत्र गत्वा वृषभाः धान्यशस्यानि खादितवन्तः। सर्वं नष्टं जातं। तथापि दयारामः तूष्णीम् एव स्थितवान्। अनन्तरं शेरसिंहः क्षेत्रस्य पार्श्वे वहन्त्याः कुल्यायाः जलं दयारामस्य क्षेत्रं यथा गच्छेत् तथा कृतवान्। तेन दयारामस्य क्षेत्रं सर्वं जलमयं जातं। तथापि दयारामः तूष्णीम् अतिष्ठत्। सः जलबन्धं रचयित्वा जलपीडां निवारितवान्। एवं शेरसिंहः विना कारणं दयारामस्य हानिं बहुधा अकरोत्। किन्तु दयारामः तु एकवारम् अपि कलहं न अकरोत्। अथ एकदा दयारामः बन्धुभिः आनीतस्य कलिङ्गफलस्य वितरणं कृतवान्। एकैकं गृहं प्रति एकैकं फलं प्रेषितं तेन। तदा शेरसिंहः, नाहं भिक्षुकः अस्मि इति कोपेन वदन् फलं प्रति प्रेषितवान्। एकस्मिन् दिने महती वृष्टिः आसीत्। तस्मिन् दिने शेरसिंहः धान्यानि वृषभशकटे आरोग्य ग्रामान्तरम् अगच्छत्। मार्गे कुल्यायाः पार्श्वे विद्यमाने पङ्के तस्य वृषभशकटस्य चक्रं निमग्नम् अभवत्। शेरसिंहस्य वृषभो चक्रं पङ्कतः उन्नेतुं महता प्रयासेनापि समर्थो न जातो। विषयोऽयम् अचिरात् एव ग्रामे प्रसृतः। तदा ग्रामस्थैः उक्तं, शेरसिंहः नितरां
दुष्टः सः अरात्रिकुल्यायां पतितः एव भवतु नाम इति। किन्तु दयारामः स्वस्य शक्तिसंयुक्तौ वृषभौ स्वीकृत्य शैरसिंहम् अन्विष्यन् गतवान् एव। तदा ग्रामीणाः तम् अवरुध्य अवदन्, दयाराम, शैरसिंहः इतः पूर्वम् एव भवतः हानिं बहुधा कृतवान् अस्ति। भवान् तु वदति स्म शैरसिंहं मारयिष्यामि एव इति, किन्तु इदानीं तु तस्य एव साहाय्यार्थं गच्छन् अस्ति भवान्, किन्तु एतत् उचितम् इति। तदा दयारामः उक्तवान्, अहम् अद्य निश्चयेन तं मारयिष्यामि, भवन्तः पश्यन्तु इति। शेरसिंहः आगच्छन्तं दयारामं दृष्ट्वा गर्वेण अवदत्, भवान् स्वस्य वृषभौ प्रतिनयतु, तावत् मह्यं भवतः साहाय्यं न आवश्यकम् इति। तदा दयारामः उक्तवान्, मयि क्रोधः अस्ति चेत् भवान् मां यथेच्छं भर्त्सयतु, मारयतु वा, किन्तु सङ्कटे मग्नं भवन्तं कथम् अहम् उपेक्ष्येय। भवतः सकटः महति पङ्के निमग्नः अस्ति, रात्रिः अपि सन्निहिता अस्ति, अतः अहम् एतस्मिन् काले भवतः वचनं न शृणोमि इति। ततः सः शेरसिंहस्य वृषभौ अपसार्य स्ववृषभौ बद्ध्वा शकटम् आकर्षत्। तस्य बलवन्तौ वृषभौ शकटं पङ्कात् निष्कासितवन्तौ। शेरसिंहः शकटं स्वीकृत्य गृहं प्रत्यागतवान्। ततः आरभ्य तस्य दुष्टस्वभावः विलुप्तः अभवत्। सः सर्वैः सह नम्रतया प्रेम्णा च व्यवहारम् आरब्धवान्।